नमः सर्वेभ्यः। प्रतिदिनं श्रूयतां मूलम् इत्यस्मिन् कार्यक्रमे सर्वेषां स्वागतम्। ओंकारेण प्रारम्भं कुर्मः। ॐ ॐ ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। वर्गविवरणानि एवं सन्ति। प्रतिदिनं वयं नववादनतः सार्धनववादनपर्यन्तं मूलश्लोकान् शृणुमः। 8 श्लोकान् शृणुमः अमरकोशतः। प्रथमवारं केवलं शृणुमः सावधानेन, अनन्तरं श्लोकस्थानि पदानि पश्यामः, अनन्तरं पुनः द्विवारं शृणुमः, अनुवदामः च। अद्य वयम् एकां क्रीडामपि क्रीडामः। यस्य ज्ञानदया सिन्धो अगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च। क्षम्यताम्। अस्तु, तर्हि अद्यतनश्लोकान् प्रति गच्छामः। शूद्रीशूद्रस्य भार्या स्यात् शूद्रातज्जातिरेव च आभीरी तु महाशूद्री जातिपुंयोगयोः समा। प्रथमं शूद्री ईकारान्त शूद्री स्त्रीलिंग मूलशब्दम् अस्ति। अर्थः अस्ति शूद्रस्य भार्या। अस्तु, मम ध्वनिः न्यूनमस्ति। इदानीं सम्यक् अस्ति वा महोदय? इदानीं पुनः अस्तु, धन्यवादः। शूद्री अनन्तरं शूद्रा, एतदपि समान अर्थकमेव। क्षम्यतां, शूद्रस्य भार्या नास्ति, अत्र शूद्रजातीया। शूद्रा इत्युक्ते शूद्रजातीया आकारान्त स्त्रीलिंग शूद्रा मूलशब्दः। अनन्तरं आभीरी। आभीरी अर्थः अपि समानमेव। ईकारान्त आभीरी मूलशब्दः। अनन्तरं महाशूद्री, ईकारान्त स्त्रीलिंग महाशूद्री मूलशब्दः। आभीरी महाशूद्री द्वयोः अर्थः आभीरी। पुनः द्विवारं शृणुमः, अनुवदामः च। शूद्रीशूद्रस्य भार्या स्यात् शूद्रातज्जातिरेव च आभीरी तु महाशूद्री जातिपुंयोगयोः समा। शूद्रीशूद्रस्य भार्या स्यात् शूद्रातज्जातिरेव च
आभीरीतु महाशूद्री जातिपुंयोगयोः समा अर्याणि स्वयमर्या स्यात् क्षत्रिया क्षत्रियाण्यपि उपाध्यायाप्युपाध्यायी यादाचार्यापि च स्वतः। पदानि पश्यामः। अर्याणि ईकारान्त अर्याणि मूलशब्दः स्त्रीलिङ्गपदमस्ति। अर्थः अस्ति वैश्यजातीय। अर्या समान अर्थः एव। आकारान्त स्त्रीलिङ्ग अर्या मूलशब्दः। अर्याणि अर्या द्वयोः अर्थः वैश्यजातीया। अनन्तरं क्षत्रिया आकारान्त स्त्रीलिङ्ग क्षत्रिया मूलशब्दः। अर्थः अस्ति क्षत्रियजातीय। अनन्तरं क्षत्रियाणि ईकारान्त क्षत्रियाणि मूलशब्दः। समान अर्थः क्षत्रियजातीय। क्षम्यताम्। अनन्तरम् उपाध्याया आकारान्त स्त्रीलिङ्ग उपाध्याया मूलशब्दः। अर्थः अस्ति स्वयं विद्योपदेशिनी इति अर्थः। अनन्तरम् उपाध्यायी अपि समान अर्थः। ईकारान्त स्त्रीलिङ्ग उपाध्यायी मूलशब्दः। अनन्तरम् आचार्या आकारान्त स्त्रीलिङ्ग आचार्या मूलशब्दः। उपाध्याया उपाध्यायी आचार्या त्रयोः अर्थः समानम्। स्वयं विद्योपदेशिनी इति। क्षम्यताम्, अत्र आचार्य इति पदस्य अर्थः अन्यत् अस्ति। स्वयं मन्त्रव्याख्यात्री इति अर्थः। आचार्य इत्युक्ते स्वयं मन्त्रव्याख्यात्री। पुनः द्विवारं शृणुमः, अनुवदामः च। अर्याणि स्वयमर्या स्यात् क्षत्रिया क्षत्रियाण्यपि उपाध्यायाप्युपाध्यायी यादाचार्यापि च स्वतः। अर्याणि स्वयमर्या स्यात् क्षत्रिया क्षत्रियाण्यपि उपाध्यायाप्युपाध्यायी यादाचार्यापि च स्वतः। अग्रे गच्छामः। आचार्याणि तु पुंयोगे यादरी क्षत्रियी तथा उपाध्यायान्युपाध्यायी कोटा स्त्री पुंसलक्षणा। पदानि पश्यामः। आचार्याणि ईकारान्त स्त्रीलिङ्ग आचार्याणि मूलशब्दः। आचार्याणि पदस्य अर्थः अस्ति आचार्य भार्या। अनन्तरम् अर्यी ईकारान्त स्त्रीलिङ्ग अर्यी मूलशब्दः। अर्थः अस्ति वैश्यपत्नी। अनन्तरं क्षत्रियी क्षत्रियी ईकारान्त स्त्रीलिङ्ग क्षत्रियी मूलशब्दः। अर्थः अस्ति क्षत्रियपत्नी। अनन्तरम् उपाध्यायानि अत्र उपाध्यायानि ईकारान्त स्त्रीलिङ्ग उपाध्यायानि मूलशब्दः। विद्योपदेष्टु भार्या इति अस्ति। विद्योपदेष्टु भार्या। अनन्तरम् उपाध्यायी अत्र पूर्वम् उपाध्यायानि इति अस्ति। इदानीम् उपाध्यायी उपाध्यायी ईकारान्त स्त्रीलिङ्ग उपाध्यायी मूलशब्दः।
अर्थः तु समानमेव, विद्योपदेष्टृभार्या। अनन्तरं पोटा आकारान्त स्त्रीलिंग पोटा मूलशब्दः। पोटा इत्युक्ते नपुंसकम्। पुनः द्विवारं शृणुमः। आचार्याणि तु पुंयोगे यादरी क्षत्रियी तथा उपाध्यायान्युपाध्यायी कोटा स्त्री पुंसलक्षणा। आचार्याणि तु पुंयोगे यादरी क्षत्रियी तथा उपाध्यायान्युपाध्यायी कोटा स्त्री पुंसलक्षणा। वीरपत्नी वीरभार्या वीरमाता तु वीरसूः जाता पत्या प्रजाता च प्रसूता च प्रसूतिका। पदानि पश्यामः। वीरपत्नी ईकारान्त स्त्रीलिंग वीरपत्नी मूलशब्दः। अर्थः अस्ति वीरस्य भार्या। वीरभार्या अपि समानार्थः। वीरभार्या आकारान्त स्त्रीलिंग वीरभार्या मूलशब्दः। अनन्तरं वीरमाता ऋकारान्त स्त्रीलिंग वीरमातृ मूलशब्दः। वीरसूः ऊकारान्त स्त्रीलिंग वीरसू मूलशब्दः। वीरपत्नी वीरभार्या वीरमाता वीरसूः। वीरस्य विषये प्रथमद्वयं वीरस्य भार्या इति अर्थः। अनन्तरं वीरमाता वीरसूः इत्युक्ते वीरस्य माता। अनन्तरं जातापत्या। जातापत्या इत्युक्ते प्रसूता स्त्री। आकारान्त स्त्रीलिंग जातापत्या मूलशब्दः। प्रजाता आकारान्त स्त्रीलिंग प्रजाता मूलशब्दः। प्रसूता आकारान्त प्रसूता मूलशब्दः। प्रसूतिका आकारान्त स्त्रीलिंग प्रसूतिका मूलशब्दः। एतानि सर्वाणि स्त्रीलिंगपदानि आकारान्त स्त्रीलिंगपदानि समानार्थकाः अपि। प्रसूता स्त्री इति अर्थः। जातापत्या प्रजाता प्रसूता प्रसूतिका। पुनः द्विवारं शृणुमः। वीरपत्नी वीरभार्या वीरमाता तु वीरसूः जाता पत्या प्रजाता च प्रसूता च प्रसूतिका। वीरपत्नी वीरभार्या वीरमाता तु वीरसूः जाता पत्या प्रजाता च प्रसूता च प्रसूतिका। स्त्रीनग्निका कोटवी स्यात् दूती संचारिके समे कात्यायन्यर्धवृद्धाया काषाय वसनाधवा। पदानि पश्यामः। प्रथमं नग्निका आकारान्त स्त्रीलिंग नग्निका मूलशब्दः। अर्थः अस्ति नग्ना इति। कोटवी ईकारान्त स्त्रीलिंग कोटवी मूलशब्दः। समान अर्थः। नग्निका कोटवी एतयोः अर्थः नग्ना। अनन्तरं दूती ईकारान्त स्त्रीलिंग दूती मूलशब्दः। अर्थः समानमेव दूती। पदस्य अर्थः अपि दूती एव। सञ्चारिका आकारान्त स्त्रीलिंग सञ्चारिका मूलशब्दः। दूती सञ्चारिका समानार्थकाः। अनन्तरं दूती इत्युक्ते अत्र स्त्रीणां वेश्याणां क्रयविक्रयणं करोति सा। अनन्तरं कात्यायनी
ईकारान्त स्त्रीलिंग कात्यायनी मूलशब्दः। कात्यायनी इत्युक्ते अर्धवृद्धा काषाय वसना अथवा च स्त्री इति। पुनः द्विवारं शृणुमः। स्त्रीनग्निका कोटवी स्यात् दूती सञ्चारिके समे कात्यायन्यर्धवृद्धाया काषाय वसनाधवा स्त्रीनग्निका कोटवी स्यात् दूती सञ्चारिके समे कात्यायन्यर्धवृद्धाया काषाय वसनाधवा सैरन्ध्री परवेश्मस्था ववशा शिल्पकारिका असिक्नी स्यादवृद्धाया प्रेष्यान्तःपुरचारिणी। अत्र पदद्वयमेव अस्ति। प्रथमं सौरन्ध्री ईकारान्त स्त्रीलिंग सौरन्ध्री मूलशब्दः। अर्थः अस्ति सैरन्ध्री। अर्थः अस्ति परवेश्मस्था स्ववशा शिल्पकारिका च स्त्री। सैरन्ध्री इत्युक्ते परवेश्मस्था स्ववशा शिल्पकारिका च स्त्री। अनन्तरं असिक्नी। असिक्नी इति ईकारान्त स्त्रीलिंग असिक्नी मूलशब्दः। अर्थः अस्ति कृष्णकेशी प्रेष्यान्तः पुरचारिणी च स्त्री। कृष्णकेशी इत्युक्ते कृष्णवर्णकेशी केशाः याः यस्याः इति अर्थः। प्रेष्यान्तः परिचारिणी इत्युक्ते परिचारिका स्त्री इति अहं चिन्तयामि। पुनः द्विवारं शृणुमः। सैरन्ध्री असिक्नी। सैरन्ध्री परवेश्मस्था ववशा शिल्पकारिका असिक्नी स्यादवृद्धाया प्रेष्यान्तःपुरचारिणी। सैरन्ध्री परवेश्मस्था ववशा शिल्पकारिका असिक्नी स्यादवृद्धाया प्रेष्यान्तःपुरचारिणी। परस्त्रीगणिका वेश्या रूपा जीवाथता जनैः सत्कृता वारमुख्या स्यात् उत्तनी शम्भली समे। प्रथमं वारस्त्री ईकारान्त स्त्रीलिंग वारस्त्री मूलशब्दः। वारस्त्री इत्युक्ते वेश्या क्षम्यताम्। अनन्तरं गणिका। गणिका अपि समानार्थः वेश्या। आकारान्त स्त्रीलिंग गणिका मूलशब्दः। अनन्तरं वेश्या आकारान्त स्त्रीलिंग वेश्या मूलशब्दः। अनन्तरपदमस्ति रूपा जीवा आकारान्त स्त्रीलिंग रूपा जीवा इति मूलशब्दः। वारस्त्री गणिका वेश्या रूपा जीवा पदचतुष्टयम् अर्थः समानं वेश्या इति। अनन्तरं वारमुख्या आकारान्त स्त्रीलिंग वारमुख्या मूलशब्दः। अर्थः अस्ति जनैः सत्कृत वेश्या। अनन्तरं कुट्टनी ईकारान्त स्त्रीलिंग कुट्टनी मूलशब्दः। कुट्टनी इत्युक्ते परनारीं पुंसा संयोजयित्री
संयोजयित्री अहं न जानामि तस्य अर्थः शम्बली ईकारान्त स्त्रीलिंग शम्बली मूलशब्दः समान अर्थः परनारीं पुंसा संयोजयित्री इति पुनः द्विवारं शृणुमः वरस्त्रीगणिकावेश्याम् रूपा जीवार्थता जनैः सत्कृता वारमुख्या स्यात् उत्तनी शम्भली समे वरस्त्रीगणिकावेश्याम् रूपा जीवार्थता जनैः सत्कृता वारमुख्या स्यात् उत्तनी शम्भली समे अन्तिम श्लोकं समापितवन्तः। इदानीं वयं क्रीडां क्रीडामः। ये क्रीडितुम् इच्छन्ति कृपया kahoot.it जालसूत्रे गत्वा अत्र एतद् अङ्कं टङ्कनं कुर्वन्तु कृपया 3479102। इदानीं वयं सर्वे जानीमः वयं सिंहादिवर्गं समाप्य मनुष्यवर्गे स्मः। अहं एतां क्रीडां मनुष्यवर्गे एतावत् पर्यन्तं यान् श्लोकान् कृतवन्तः तद्विषये वयं क्रीडामः। कृपया सर्वे kahoot.it जालसूत्रे गच्छन्तु। Whoever wants to play, please go to kahoot.it and use the number passcode 3479102. chat मध्ये अपि प्रेषयिष्यामि। इदानीं समयम् अस्ति इतोपि, अतः क्रीडां क्रीडामः। कृपया आगच्छन्तु ये क्रीडितुम् इच्छन्ति। किञ्चित् निरीक्षणं कुर्मः। अस्तु, तर्हि अन्यः वा कोऽपि कापि क्रीडितुं न इच्छन्ति चेत् प्रारम्भं कुर्मः। सञ्चारिका पदस्य अर्थः। दूती सम्यक्। स्नुषा पदस्य अपरं नाम। अपरः सम्यक्। पञ्चजनः ह्यस्तरवर्गे परह्यः वा कृतवन्तः। समीचीनम्।
वारस्ति अद्यतनवर्गे एव कृतवन्तः वारस्ति। वारस्त्री इत्युक्ते वेश्या अर्थः गणिका। गणिका वेश्या वारस्त्री समानार्थकः। ह्यस्तनवर्गे कृतवन्तः योषित् योषा ह्यस्तनवर्गे कृतवन्तः योषित् योषा श्रीमन्तिनी प्रतिपदर्शिनी वामा स्त्रीणाम् अन्याः शब्दाः समानार्थकः। पोटा इत्युक्ते पोटा इत्युक्ते नपुंसकम्। आचार्याणि पदस्य अर्थः। आचार्य भार्या सम्यक्। मर्त्यः पदस्य अर्थः। समीचीनं। मनुष्यः मर्त्यः इत्युक्ते मनुष्यः। जातापत्या इत्युक्ते सम्यक्। वरारोहा इति पदस्य अर्थः। ह्यस्तनवर्गे वा परह्यः वा कृतवन्तः। अत्यन्तोत्कृष्टा स्त्री। बहु उत्तमं क्रीडितवन्तः। अभिनन्दनानि। अस्तु विरमामः। शान्तिमन्त्रम् उक्त्वा विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः सर्वेभ्यः। धन्यवादः भगिनी। धन्यवादः। धन्यवादः भगिनी। धन्यवादः। इदानीं कथामाला कार्यक्रमः भविष्यति। कृपया सर्वे अत्रैव स्थित्वा शृण्वन्तु कथाम्।